शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं रूपाणाम् एकदन्तम् उपास्महे। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं रूपाणाम् एकदन्तम् उपास्महे। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं रूपाणाम् एकदन्तम् उपास्महे। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं रूपाणाम् एकदन्तम् उपास्महे। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं रूपाणाम् एकदन्तम् उपास्महे। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं रूपाणाम् एकदन्तम् उपास्महे। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा।
शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। गजाननं भूतगणाधिसेवितं कपिध्वम्बुफलचारुभक्षणम् उमासुतं शोकविनाशकारकम् नमामि विघ्नेश्वर पादपङ्कजम्। सजयति सिन्धूरवदनो देवो यत्पादपङ्कजस्मरणम् वासरमणिरिन तमसां राशीन्नाशयति विघ्ननां सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूमकेतुर्गणाध्यक्षो फालचन्द्रो गजाननः वक्रतुण्ड शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः। षोडशैतानि नामानि यः पठेच्चनुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटै चैव विघ्नस्तस्य न जायते। विघ्नध्वान्ता निवारणैक तरणिर्विघ्नाटवीह्यववा द्विघ्नव्यालकुलस्य मत्तगरुडो विघ्नेव पञ्चाननः विघ्ने तुंगा गिरिप्रभेदना सविर्विघ्नाब्धिकुम्भोद्भवो विघ्नाघौग घन प्रचंड पवनो विघ्नेश्वरः पातु माम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। गजाननं भूतगणाधिसेवितं कपिध्वम्बुफलचारुभक्षणम् उमासुतं शोकविनाशकारकम् नमामि विघ्नेश्वर पादपङ्कजम्। सजयति सिन्धूरवदनो देवो यत्पादपङ्कजस्मरणम् वासरमणिरिन तमसां राशीन्नाशयति विघ्ननां सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः
लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूमकेतुर्गणाध्यक्षो फालचन्द्रो गजाननः वक्रतुण्ड शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः षोडशैतानि नामानि यः पठेच्चनुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटै चैव विघ्नस्तस्य न जायते विघ्नध्वान्ता निवारणैक तरणिर्विघ्नाटवी ह्यववा द्विघ्नव्यालकुलस्य मत्तगरुडो विघ्नेव पञ्चाननः विघ्ने तुंगा गिरिप्रभेदना सविर्विघ्नाब्धि कुंभोद्भवो विघ्नाघौग घन प्रचंड पवनो विघ्नेश्वरः पातु माम् इति श्री गणपति वंदनम्। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्राधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं ऐरों ह्रूं ह्रः हेरम्बाय नमो नमः। स्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्यं हाय सततं मोदकप्रिय सिन्धूरारुणवश्च पूजितो वरदायकम् ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्राधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं ऐरों ह्रूं ह्रः हेरम्बाय नमो नमः। स्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्यं
प्रदस्त्यं हाय सततं मोदकप्रिया सिन्धूरारुणवश्च पूजितो वरदायक ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्राधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रूं ऐरों ह्रूं ह्रः हेरम्बाय नमो नमः। स्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्यं हाय सततं मोदकप्रिया सिन्धूरारुणवश्च पूजितो वरदायक इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्यं देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्च। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां
पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः देवस्य त्वासवितुः पसवेश्विनुर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः देवस्य त्वासवितुः पसवेश्विनुर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः देवस्य त्वासवितुः पसवेश्विनुर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः देवस्य त्वासवितुः पसवेश्विनुर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः देवस्य त्वासवितुः पसवेश्विनुर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे
पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसंभव त्रामिहां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। मौञ्जीकृष्णाजीनधरं नागायज्ञोपवीतिरं बालेन्दुसकलं मौळा वन्देऽहं गणनायकम्। चित्ररत्नाविचित्राङ्गं चित्रमालाविभूषितं कामरूपाधरं देवं वन्देऽहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं
पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्य देवासुरमहावे योद्धुकामं महावीरं वन्देऽहं गणनायकम् यक्षकिन्नरा गन्धर्वा सिद्धविद्याधरैः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिका हृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जीकृष्णाजीनधरं नागायज्ञोपवीतिनं बालेन्दुसकलं मौळा वन्देऽहं गणनायकम् चित्ररत्नाविचित्राङ्गं चित्रमालाविभूषितं कामरूपाधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषकोत्तममारुह्य देवासुरमहावे योद्धुकामं महावीरं वन्देऽहं गणनायकम् यक्षकिन्नरा गन्धर्वा सिद्धविद्याधरैः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिका हृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्
గణాష్టకమిదం పుణ్యం యః పఠేత్ సతతం నరః సిద్ధ్యంతి సర్వకార్యాణి విద్యావాన్ ధనవాన్ భవేత్ ఇతి శ్రీ గణనాయకాష్టకం. అడుగడుగు దండాలు పెట్టేము ఆది దేవుడా మమ్మేలే నాథుడా మా గణనాథుడా. అడుగడుగు దండాలు పెట్టేము ఆది దేవుడా మమ్మేలే నాథుడా మా గణనాథుడా. ఎలుక పైన తిరిగేవు సామే లోకమంత ఏలేవు, ఎలుక పైన తిరిగేవు లోకమంత ఏలేవు. చిన్ని చిన్ని కొడుములిస్తే చిందులేసి ఆడేవు. జై జై నాయక జై జై వినాయక జయములిచ్చు నాయక మా బొజ్జ నాయక. జై జై నాయక జై జై వినాయక జయములిచ్చు నాయక మా బొజ్జ నాయక. అడుగడుగు దండాలు పెట్టేము ఆది దేవుడా మమ్మేలే నాథుడా మా గణనాథుడా. తొలి పూజ నీకు చెయ్యాలి అంతే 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 చేయలేని వాడి బతుకు కష్టాల సంతే. సంతే సంతే తల వంచి మొక్కేను బ్రహ్మదేవుడే ఆ బ్రహ్మదేవుడే నీ ముందు మేమెంత గడ్డి పరకలంత సామి. జై జై నాయక జై జై వినాయక జయములిచ్చు నాయక మా బొజ్జ నాయక. జై జై నాయక జై జై వినాయక జయములిచ్చు నాయక మా బొజ్జ నాయక. అడుగడుగు దండాలు పెట్టేము ఆది దేవుడా మమ్మేలే నాథుడా మా గణనాథుడా. అమ్మా నాన్నలే తొలి దైవమన్నావు తొలి దైవమన్నావు మూడు చుట్లు చుట్టి నీవు గణనాథుడయ్యావు గణనాథుడయ్యావు. బుద్ధిశాలివయ్య నీవు బుద్ధి నాయక మా సిద్ధి నాయక. నిన్ను నమ్మి చెడినవాడు భూమి మీద లేడయ్యా. జై జై నాయక జై జై వినాయక జయములిచ్చు నాయక మా బొజ్జ నాయక. జై జై నాయక జై జై వినాయక జయములిచ్చు నాయక మా బొజ్జ నాయక. అడుగడుగు దండాలు పెట్టేము ఆది దేవుడా మమ్మేలే నాథుడా మా గణనాథుడా. భాద్రపద మాసాన వచ్చేవు స్వామి వచ్చేవు స్వామి భక్తులను దీవించి వెళ్ళేవు స్వామి వెళ్ళేవు స్వామి. ఎన్నెన్ని జన్మాల మా పుణ్యమో నిన్ను పూజించగా ప్రతి ఏడు మా ఇంట కొలువు తీరే నాయక. జై జై నాయక జై జై వినాయక జయములిచ్చు నాయక మా బొజ్జ నాయక. జై జై నాయక జై జై వినాయక జయములిచ్చు నాయక మా బొజ్జ నాయక. అడుగడుగు దండాలు పెట్టేము ఆది దేవుడా